अनन्ताय नागाधिपतये अश्वतरनामधेयाय श्वेतवर्णाय अतलादिसप्तलोकेश्वराय चक्रहस्ताय गरुडवाहनाय नमः ॐ ये ोचने दिवो येवा सूर्यस्य रश्मिषु येषामस् सुषदकृतं तेभ्यः सर्पेभ्यो नमः ॐ सर्पापसर्पभद्रन्ते दूरं गच्छ महायशाः जनमे जययागान्ते आस्तिकवचनं शृणु आस्तिकवचनं श्रुत्वा यः सर्पो न निवर्तते स तथा भिद्यते मूर्ध्ना गिरिर्वज्रहतो यथा ॐ ये तत्सर्पः शिवकण्ठभूषः लोकोपकाराय भुवं वहन्तः भूतैः समेतः मणिभूषताङ्गः गृहाण पूजां परमं नमो नमः कल्याणरूपं पणिराजमार्गं नानाफणामण्डलराजमानम् भक्त्यैकगम्यं जनता शरण्यम् यजाम्यहं स्वकुलाभिवृद्धये ॐ अश्वतरनागाय विद्महे अनन्तनामधेयाय धीमहि तन्नः सर्पव्यापकः प्रचोदयात् ॐ नवकुलाय विद्महे विशदन्ताय धीमहि तन्नः सर्पः प्रचोदयात् ॐ नमस्तु सर्पेभ्यो एके च पृथिवीमनुः येऽन्तरिक्षे ये दिवि सर्पेभ्यो नमः ॐ सर्वे नागाः प्रियताम् ये केचित्पृथिवीतले ये च हेलिमरिचिस्थाये अन्तरे दिवि संस्थिताः ये नदीषु महानागाः ये सरस्वतिगामिनः ये च वापि तडागेषु सर्वेषु वै नमः ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकी प्रमुखा च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा रुद्रलोके च ये सर्पाः तक्षकप्रमुखस्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा सर्पसत्रे च ये सर्पाः आस्तिकेने च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा प्रलये चैव ये सर्पाः कर्कोटकप्रमुखाश्रये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पाः वै अरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा ये सर्पाः पार्वतायेषु दरीसन्धिषु संस्थिता नमोस्तु देव्यः सुप्रीताः प्रसन्ना सन्तु मे सदा ग्रामे वा यदि वारण्ये सर्पा प्रचरन्ति नमोऽस्तु देव्यः सुप्रीतः प्रसन्ना सन्तु मे सदा पृथिव्यां ये सर्पाः ే సర్పబిల సంస్థి నమోస్ తేభ్యుప్రీత ప్రసన్నా సుతు మే సదా రసతర్పాబల నమోస్ తేభ్యం సుప్రీత ప్రసన్నా సు మే స ॐ नमो मानसायै जरत्कारुज्यगौरी मानसा, जरत्कारु मानसा सिद्धयोगिनी वैष्णवी नागभगिनी शैवी नागेश्वरी तथा जरत्कारुप्रियास्तिकमाता विषहरेति च महाज्ञानयुतश्चैव सा देवी विश्वपूजिता द्वादसहितानि नामानि पूजाकाले च यः पठेत् तस्य नागभयं नास्ति तस्य वंशोद्भवस्य च नागभीते च शयने नाग्रस्ते च मन्दिरे नागक्षते महादुर्गे नागवेष्टितविग्रहे इदं स्तोत्रं पठित्वा तु मुच्यते नात्र संशयः नित्यम् पठेद्यत् दृष्ट्वा नागवर्गा पलाम्यते नागौधं भूषणं कृत्वा स भवेत् नागवाहनाः नागासनो नागतल्पो महासिद्धो नरः ॐ ह्रीं तत्कारिणी मत्कारिणी विषहारिणी विषरूपिणी विषंहना इन्द्रस्य वज्रेण समः ीं क्रों काककङ्क गृद्रोलुका सर्पवृच्छिकादिमहाविषं निर्विषं कुरु कुरु हुम्पट् स्वाहा ॐ ह्रीं श्रीं क्लीं ऐं मानसादेव्यै स्वाहा ॐ हंसः ॐ कुरुकुळ्ळे फट् स्वाहा ॐ सुवर्णरेखे कुक्कुटविग्रहरूपिणी स्वाहा अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं ध्रुतराष्ट्रं तक्षकं काडियं तथा एतानि नवनामानि नागाना च महात्मनां सन्तानं प्राप्यते सूनं सन्तानस्य च रक्षकाः सर्वबाधा विनुर्मुक्ता सर्वत्र विजयी भवेत् सुपन्नं वैनतेयं च नागारिं नागभूषणं जैवातृकं विशारिं च अजितं विश्वरूपिणीं गरुत्मन्तं कगश्रेष्ठम् तार्क्ष्यं कस्यपनन्दनम् एतानि द्वादशनामानि गरुडं च महात्मना विषात् नास्ति भयं तस्य सर्वत्र विजयी भवेत् ॐ क्षिपकृशानुभार्या स्वाहा ॐ श्रीं क्षौं श्रीं गरुडप्रभञ्जय प्रभञ्जय प्रमोदय प्रमोदय वित्रासय वित्रासय स्वाहा सर्प विषहरं भीषय भीषय सर्वं दहदः भस्मी कुरु भस्मी कुरु स्वाहा ॐ पक्षि स्वाहा ॐ ह्रीं ह्रौ रुण्डायै स्वाहा ॐ जूं शूं हूं फट् ॐ आं आस्तिकमहरुषये नमः ॐ नमो भगवते महागरुडाय పక్షీంద్రాయ విష్ణువల్లభాయోక్య పరిపూజితా ఉగ్ర రూపాయ వజ్రనఖాయ వజ్రముఖాయ వజ్రతుండాయ वज्रपुच्छाय वज्रपक्षानलशरीराय वज्रदन्ताय ॐ ईं मैं ॐ ह्रीं महागरुणाय अस्मिन् आविष आविष दुष्टानां विषं नाशय नाशय प्रैलोकानां विषं दारय दारय सर्पविषं नाशय नाशय हन हनदः भस्मीकुरु स्वाहा ॐ नमो अष्टकुलनागभूषणाय शोणितलिप्ताङ्गाय सप्त पातालवासिनी जगद्विष्णोद्धरणाय महाशैलविशालगोत्राय अरुणारुणरुचये पुरुषोत्तमवाहनाय विनतानन्दकराया, त्रैलोक्यविक्षोभणकारणाय देवदानवगन्धर्वमदमधनाय हन हन विघ्न नमः नमस्ते वैनतेय नमस्ते विहगाधिप पन्नगे नमस्तेस्तु नमस्ते गरुडाय च वन्दे पतत्रीणां श्रेष्ठविनीतानन्दवर्धनं नागान्तकं महासौर्यं गरुडं विष्णुवाहनं तुष्टये पुष्टये चैव ుజయాయమృత్యుజయా అన్ని రకాల కాల సర్ప దోషాలు కేతు కుజ దోషాలు తొలగుతాయి వివాహం కాని వారికి వివాహం ఆరోగ్య ప్రాప్తి சாணம் லாரிக்கு சந்தானம் பிராப் கலாக்க ஓம் த